आतनुष्व प्रतनुष्व ऊर्ध्वमादवसुन्धमा आदित्ये चन्द्रवर्णानां गर्भमादेः पुमानो यतसिक्तकं सूर्यगतं चन्द्रमसे रसंकृतिः वारादं जनयाग्नेके एको रुद्रपुच्यते असंख्याता सहस्राणि स्वर्यते न चतुष्यते एवमेतन्निबोधत आमन्त्रैरिन्द्रहरिभिः यामि मयूररोमभिः माक्पाके चिन्ये मुरिन्नपाशनः निधन्वेवतायिमि अणुभिश्च महद्भिश्च निगुष्वैरसमायुधैः कालैर्हरित्वमापन्नैः इन्द्राया हि सहस्रयुगो अग्निर्विभ्राष्टिवसनः वायुश्वेतसिकदृगः संवत्सरो विशुवर्णैः नित्यास्तेन चरास्तवा सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्योम् इन्द्रागच्छ हरिव आगच्छ मेधातिथिः मेषवृषस्वस्वमेने गौरावस्कन्धहिल्लाये जरा कौशिकब्राह्मणगौतमब्रुवाणा శరవణభవాయ నమః. ఈరోజు మంగళవారం సందర్భంగా